पश्यन्तु अहं स्क्रीन् शेर् करोमि। वाक्यव्यवहारपुस्तकस्य षष्ठपाठं वयं पठामः। भवती पश्यति वा? द्रष्टुं आम् शक्नोति महोदय। वा? आम्। आम् महोदय। वाक्यव्यवहारपुस्तकस्य प्रथम स्तवकः षष्ठः षष्ठः पाठः। पाठः। अहं त्वम्। अहम् अध्यापकः, त्वं त्वं छात्रः। छात्रः। अहं वृद्धः, त्वं त्वं बालः। बालः। अहम् आचार्यः, त्वं त्वं शिष्यः। शिष्यः। अहं नृपः, त्वं त्वं सेवकः। सेवकः। अहं कुम्भकारः, त्वं त्वं स्वर्णकारः। स्वर्णकारः। अहं वैद्यः, त्वं त्वं रुग्णः। रुग्णः। अहं भक्तः, त्वं त्वं देवः। देवः। अहम् आरक्षकः, त्वं त्वं चोरः। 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 उत्तमम्। एवं स्त्रीलिङ्ग अपि समानमस्ति। अहम् अध्यापिका, त्वं त्वं छात्रा। छात्रः। अहं वृद्धा, त्वं त्वं बाला। बाला। अनन्तरं भवती अहम् वदतु। अहं वैद्या, त्वं रुग्णा। अहम् अग्रजा, त्वम् अनुजा। अहं जननी, त्वं पुत्री। अहं स्थूला, त्वं कृशा। अहं स्वामिनी, त्वं सेविका। अहं गायिका, त्वं नर्तकी। हम्म, बहु सुन्दरं। स्पष्टं वा? आम् अहं महोदय। त्वम्। त्वं अहं शिक्षकः, त्वं छात्रा। छात्रा। अहं पुरुषः, त्वं महिला। हा? आम् अहं महोदय। भारतीयः, त्वं भारतीया। स्पष्टम्? आम् अहम् महोदय। अहं चिन्तयतु। अहं शिक्षकः, त्वं छात्रा। अहम् अध्यापकः, त्वं छात्रा। हम्म? अहं राजकुमारः, त्वम् आस्था। आम् स्पष्टं वा? महोदय। हाँ। आम्। तर्हि अहं त्वं। त्वं कः? त्वं का? अहं शिष्या। अहं कः? त्वम् अध्यापकः। स्पष्टं वा? आम् इदानीं महोदय। वयम् एकवचने, द्विवचने, बहुवचने जानीमः। अहम्, आवां, वयम्। वयम्। अहम्, आवां, वयम्। आवां वयम्। अहं वैद्यः, आवां वैद्यौ, आवां वैद्यौ। वयं वयं वैद्याः। वैद्याः। अहम् अध्यापकः, आवाम् आवाम् अध्यापकौ, अध्यापकौ। वयम् वयम् अध्यापकाः। अध्यापकाः। अहम् अध्यापिका, आवाम् आवाम् अध्यापिके, अध्यापिके। वयम् वयम् अध्यापिकाः। अध्यापिकाः। अहं बालिका, आवां आवाम् बालिके। बालिके, वयं वयम् बालिकाः। बालिकाः। स्पष्टं वा? आम् महोदय। अनन्तरम् अहं स्वर्णकारः, आवां स्वर्णकारो, स्वर्णकारो। वयं वयं स्वर्णकाराः। स्वर्णकाराः। उत्तमम्। अनन्तरं वदतु। अहं चालकः। आवां चालकौ। वयं चालकाः। अहं रजकः। आवां रजकौ। वयं रजकाः। अहम् उद्यानपालकः। आवाम् उद्यानपालकौ। वयम् उद्यानपालकाः। अहं सौचिकः। वयं सौचिको। आवां सौचिको। वयं सौचिकाः। अहं न्यायाधीशः। आवां न्यायाधीशौ। वयं न्यायाधीशाः। अहं चिकित्सकः। आवां चिकित्सकौ। वयं चिकित्सकाः। अहं पत्रवाहकः। आवां पत्रवाहकौ। वयं पत्रवाहकाः। अहं गोपालकः। आवां गोपालकौ। वयं गोपालकाः। अहं हस्तिपकः। आवां हस्तिपकौ। वयं हस्तिपकाः। अहं सैनिकः। आवां सैनिकौ। वयं सैनिकाः। अहं लेखिका। आवां लेखिके। वयं लेखिकाः। अहम् उपचारिका। आवाम् उपचारिके। वयम् उपचारिकाः। अहं शिक्षिका। आवां शिक्षिके। वयं शिक्षिकाः। अहं बालिका। आवां बालिके। वयं बालिकाः। अहं नर्तकी। आवां नर्तक्यौ। वयं नर्तक्यः। अहं गृहिणी। आवां गृहिण्यौ। वयं गृहिण्यः। अहं नारी। आवां नार्यौ। वयं नार्यः। अहं पुत्री। आवां पुत्र्यौ। वयं पुत्र्यः। अहं गायिका। आवां गायिके। वयं गायिकाः। बहु सुन्दरम्। स्पष्टं वा?
आम् महोदय। तर्हि अहम् आवां वयम् वयम्। स्पष्टम् अहम् आवां आम् वयम् महोदय। इदानीं पश्यतु वयं पूर्वं पठितवन्तः बालकः अस्ति बालकौ स्तः सः बालकाः सन्ति बालकाः सन्ति। वा सः बालकः अस्ति तौ बालकौ स्तः ते बालकाः सन्ति सन्ति। अस्ति स्तः सन्ति वयं पठितवन्तः अधुना पश्यन्तु अस्मि स्वः स्मः अहम् अस्मि सः अस्ति अहम् अस्मि तौ स्तः आवां स्वः ते सन्ति वयं स्मः सः अस्ति वयं तौ स्मः। स्तः ते सन्ति अहम् अस्मि आवां स्वः वयं स्मः स्पष्टं वा आम् एवम् महोदय। अस्मि स्वः स्मः अहम् आवां वयम् इति उत्तमपुरुषः अस्ति उत्तमपुरुषः नाम फर्स्ट पर्सन अहम् आवां वयम् अहम् आवां अस्तु वयम्। आम् महोदय। एवम् अभ्यासं कुर्मः अहं वैद्यः अस्मि आवां वैद्यौ आवां स्वः वैद्यौ स्वः वयं वयं वैद्याः वैद्याः स्मः। स्मः अनन्तरम् अहम् अध्यापकः अस्मि आवाम् अध्यापकौ स्वः वयम् अध्यापकाः स्मः। अहम् अध्यापिका अस्मि आवाम् अध्यापिके स्वः वयम् अध्यापिकाः स्मः। अहं बालिका अस्मि आवां बालिके स्वः वयं बालिकाः स्मः। बहु सम्यक् स्पष्टं वा तर्हि अहम् आम् अस्मि महोदय। आवां स्वः वयं स्मः अत्रैव स्मः। अस्ति तथैव अभ्यासः भवती स्वयं लिखतु अस्तु आम् महोदय। यथा इदानीं क्रियापदमपि वयं किञ्चित् जानीमः पश्यन्तु छात्रः पठति छात्रौ पठतः छात्राः पठन्ति पठन्ति। प्रथमपुरुषे अहम् अस्मि। प्रयोगः अस्ति किन्तु अत्र उत्तमपुरुषे अहम् आवां वयम् तत्र किं भवति अहं अहं छात्रः पठामि। अस्मि आवां आवां छात्रौ पठावः। स्वः वयं छात्राः स्मः अहं पठामि आवां आवां पठावः पठावः। वयं पठामः वयं पठामः। स्पष्टं वा सः आम् पठति महोदय। तौ पठतः ते पठन्ति किन्तु अहं पठामि आवां पठावः पठावः वयं पठामः। पठामः पठामि पठावः पठामः। पठामः लिखति पठामः। परिवर्तयतु लिखति लिखति लिखतः लिखन्ति न लिखसि न न न लिखतः लिखति। अहं प्रथमपुरुषे वदामि भवती उत्तमपुरुषे लिखामि। परिवर्तयतु हा आम् महोदय। लिखामि लिखावः लिखामः लिखामः। हा त्रिषु वचनेषु वदतु अस्तु आ, वदतु गायति गा गायामि गायावः गायामः। वदति वदति व- वदामि वदावः वदामः। पृच्छामि पृच्छति पृच्छामि पृच्छावः पृच्छामः। पृच्छामि पृच्छावः पृच्छामि पाठयति पृच्छामः। पाठयामि पाठयाव पाठयामः। स्पष्टं वा उत्तमपुरुषे आम् प्रयोगः महोदय। अस्ति इदानीं द्वितीयवाक्यं भवती वदतु अहम् अध्यापकः अहम् अध्यापकः अस्मि आवाम् अध्यापकौ स्वः वयम् अध्यापकाः स्मः। अहं पाठयामि आवां पाठयाव वयं पाठयामः। अहं शिष्यः अस्मि आवां शिष्यौ स्वः वयं शिष्याः स्मः। अहं नमामि आवां नमामि आवां नमामः नमावः वयं नमामः। अहं जनकः अस्मि आवां जनकौ स्वः वयं जनकाः स्मः। अहं कथयामि आवां कथ्याव वयं कथयामः। अहं कथयामि सचिवः कथयामि नास्ति कथयामि कथयामि कथयावः उत्तमं सम्यक् कथयावः सम्यक् कथयामः। हम्म, अहं अनन्तरं सचिवः अस्मि अहं सचिवः अस्मि आवां सचिवौ स्वः वयम् सचिवाः स्मः। अहम् वयं न आदिशां वयं वयं हम्म, सम्यक्
इदानीं वदतु अहं अहम् आदिशामि, वयम् आदिशावः, न वयं न आवाम् आवाम् आदिशावः, आ, आवाम् आदिशावः, वयम् आदिशामः। अहं हम्म, प्राध्यापिका अस्मि, आवां प्राध्यापिके स्वः, वयं प्राध्यापिकाः स्मः। अहं अस्तु प्रविशामि, आवां प्रविशावः, वयं प्रविशामः। उत्तमं सम्यक् स्पष्टं वा आं एवं महोदय। अभ्यासः 56 56 अस्तु महोदय। एवं भवती स्वयं लिखतु अभ्यासः एव अस्ति वयम् अग्रे अस्तु पठामः महोदय। तर्हि अहम् आवां वयं स्पष्टम् इदानीं आं महोदय। त्वं युवां यूयम् यूयं, यथा त्वं युवां यूयं त्वं छात्रः युवां छात्रौ युवां छात्रौ, यूयं यूयं छात्राः, छात्राः त्वं बालकः युवां युवां बालकौ बालकौ, यूयं यूयं बालकाः, बालकाः त्वं छात्राः युवां युवां छात्रे छात्रे यूयं छात्राः छात्राः। स्पष्टं वा आं एवं महोदय। त्वं बालकः युवं बालकौ यूयं यूयं बालिकाः बालकाः, अनन्तरं त्वं तरुणः, युवां तरुणौ, यूयं तरुणाः, त्वं नम्रः, युवां नम्रौ, यूयं नम्राः, त्वं छात्रः, युवां छात्रौ, यूयं छात्राः, त्वं तक्षकः, युवां तक्षकौ, यूयं तक्षकाः, त्वं सैनिकः, युवां सैनिकौ, यूयं सैनिकाः, त्वं नटः, युवां नटौ, यूयं नटाः। बहु सुन्दरं स्त्रीलिङ्गे अपि तथैव त्वं छात्रा युवां छात्रे यूयं यूयं छात्राः छात्राः, त्वं पश्यतु बालिका। पुंलिङ्गे स्त्रीलिङ्गे परिवर्तनं नास्ति त्वं त्वमेव अस्तु आं त्वम् महोदय। इति भवति यथा पुंलिङ्गे सः स्त्रीलिङ्गे सा नपुंसकलिङ्गे तत् इति तत् परिवर्तनमस्ति किन्तु त्वम् इति परिवर्तनं नास्ति त्वं छात्रः त्वं छात्रा यूयं, अस्तु त्वं यूयं, मित्रम् एवं त्वं छात्रा त्वं छात्रे युवां छात्रे यूयं छात्राः अनन्तरं त्वं त्वं बालिका त्वं बालिका, युवां बालिके, यूयं बालिकाः, त्वं त्वं गायिका, युवां गायिके, यूयं गायिकाः, त्वं महिला, युवां महिले, यूयं महिलाः, त्वं श्रेष्ठा, युवां श्रेष्ठे, यूयं श्रेष्ठाः। उत्तमम् अनन्तरं त्वं पुत्री युवां पुत्र्यौ यूयं यूयं पुत्र्यः पुत्रयः, त्वं अनन्तरं नर्तकी, युवां नर्तक्यौ, यूयं नर्तक्यः, त्वम् अभिनेत्री, युवाम् अभिनेत्र्यौ, यूयम् अभिनेत्र्यः, त्वं गृहिणी, युवां गृहिण्यौ, यूयं गृहिण्यः, त्वं स्वामिनी, युवां स्वामिन्यौ, यूयं स्वामिन्यः। बहु सुन्दरम् इदानीं वयं क्रियापदं जानीमः पश्यतु सः अस्ति तौ स्तः ते सन्ति अहम् अस्मि आवां स्वः वयं स्मः आवां किन्तु त्वम् असि स्मः, त्वम् असि त्वं छात्रः असि असि, युवां छात्रौ स्तः सि, यूयं छात्राः स्यु, स्तः असि स्थ, स्तः स्तः स्पष्टं वा त्वं स्थ। बालकः असि आं युवां महोदय। बालकौ स्तः यूयं बालकाः स्तः त्वं छात्रा स्थ, असि युवां छात्रे स्तः युवां यूयं छात्रे स्थ, छात्राः स्तः छात्राः स्थ। इदानीं किञ्चित् अभ्यासं कुर्मः त्वं धनिकः असि युवां धनिकौ स्तः यूयं धनिकाः स्तः द्वितीयवाक्यं वदतु त्वं वीरः असि, युवां वीरौ स्थ, यूयं वीराः स्थ। त्वम् अम्बा असि, युवाम् अम्बे स्थ, यूयम् अम्बाः स्थ। त्वं आस्ते भगिनी असि, द्विवचने द्विवचने स्तः बहुवचने स्थ, स्तः द्विवचने स्थ, स्तः स्तः स्थः, हा स्थः। इदानीं वदतु त्वं त्वं भगिनी असि, युवां भगिन्यौ स्तः, यूयं भगिन्यः स्थ। त्वं हा पुत्रः असि, युवां पुत्रौ स्तः, युवां यूयं हम्म, पुत्राः स्तः। त्वं प्रियः असि, युवां प्रियौ स्तः,
यूयं प्रियाः स्थ। त्वं नर्तकी असि युवां नर्तक्यौ स्थः यूयं नर्तक्यः स्थ। त्वं पुत्री असि युवां पुत्र्यौ स्थः यूयं पुत्र्यः स्थ। त्वं सुन्दरी असि युवां सुन्दर्यो स्थः यूयं सुन्दर्यः स्थ। त्वं चतुरः असि युवां चतुरौ स्थः यूयं चतुराः स्थ। सम्यक्। अस्तु, अनन्तरं वयं क्रियापदानि पठामः। पश्यन्तु, तं छात्रः असि युवां छात्रौ स्तः यूयं स्तः छात्राः स्त। त्वं स्थ पठसि युवां पठतः पठतः यूयं पठथ। पठत त्वं लेखकः असि युवां लेखकौ स्तः यूयं लेखकौ लेखकाः स्तः स्तः। त्वं लिखसि युवां युवां लिखतः लिखतः यूयं यूयं लिखथ। लिखथ। इदानीं वदतु तृतीयवाक्यं। त्वम् ईश्वरः असि युवाम् ईश्वरौ स्तः यूयम् ईश्वराः स्थ। त्वं रक्षसि युवां रक्षतः यूयं रक्षथ। त्वं प्रबुद्धः असि युवां प्रबुद्धौ स्तः यूयं प्रबुद्धाः स्थ। त्वम् उपदिशसि युवाम् उपदिशथः यूयम् उपदिशथ। त्वं जननी असि युवां जनन्यौ स्तः यूयं जनन्यः स्थ। त्वं पालयसि युवां पाल्यथ यूयं पाल्यथ। त्वं धनिकः असि युवां धनिकौ स्तः यूयं धनिकाः स्थ। त्वं यच्छसि युवां यच्छथ यूयं यच्छथ। उत्तमं, स्पष्टं वा? आं महोदय। एवम् अनन्तरमपि अभ्यासः अस्ति, भवतः स्वयं पठतु। किन्तु अधुना पश्यन्तु, एतत् किञ्चित् स्मरतु। आं महोदय। आ, अत्र अहम् अस्ति अध्यापकः अस्मि। न न अत्र अस्ति स्तः सन्ति, असि स्तः स्त, अस्मि स्वः स्मः। प्रथमे अस्ति स्तः सन्ति, प्रथमपुरुषः एकवचनं द्विवचनं बहुवचनं। बहुवचन। असि स्तः स्त, केवलम त्वम असि युवाम स्तः यूयम स्तः। इसमें सिर्फ त्वम युवाम यूयम इन तीनों का ही प्रयोग होगा और कोई जी शब्द महोदय। का प्रयोग नहीं होगा। प्रयोग नहीं असि होगा। स्तः स्तः, सिर्फ त्वम से असि युवाम स्तः यूयम स्तः, इसमें ही प्रयोग होता है। ठीक है। और आं अस्मि महोदय। स्वः स्मः, अहम अस्मि आवाम स्वः वयम स्मः। अस्मि स्वः स्मः के लिए सिर्फ अहम आवाम वयम अहम् आवां और वयं कोई शब्द प्रयुक्त नहीं होता। नहीं होगा। असि स्थः स्थ के लिए सिर्फ त्वम युवम यूयम और कोई शब्द प्रयुक्त नहीं होता है। और बाकी रहता है कौन? न अस्ति स्तः सन्ति। सन्ति इसमें स ते आपको ति। जितने भी सारे शब्द है इसमें चला जाता जी है। सः महोदय। अस्ति, तौ स्तः, ते सन्ति, सा अस्ति, ते स्तः, ताः सन्ति, तत् अस्ति, ते स्तः, तानि सन्ति। एषा ठीक है। अस्ति एते हाँ स्तः हाँ, एषः अस्ति, एताः एतौ स्तः, एते सन्ति। ऐसे करके जितने भी सारे शब्द है कि नहीं। अभी आं आपका महोदय। परीक्षा लिया जाएगा। कैसे ना, यहाँ पर है प्रथम वाक्यम किं वदतु। अहम् अध्यापकः अस्मि। त्वं छात्रः असि। अहं वैद्यः अस्मि। न त्वं न, एवं न वदतु। अहम अध्यापकः अस्मि, अनन्तरं अच्छा यूयं। यूयं वैद्याः स्थ आवां हाँ, मित्रे स्वः। हाँ, त्वं उत्तमम्। छात्रः असि। वयं छात्राः स्मः युवां छात्रे स्तः। अहं वैद्यः अस्मि। वयं राजपुत्राः स्मः ते कन्ये कन्ये। स्तः स्तः। हाँ। हम्म, त्वं रुग्णः असि। ताः बालिकाः सन्ति तौ बालौ स्तः। अहं सेवकः अस्मि। यूयम् अर्चकाः स्तः एतौ नृपौ स्तः। अहं छात्रा अस्मि। ताः महिलाः सन्ति तौ सचिवौ स्तः। त्वं सेवकः असि। ते धनिकाः सन्ति एतौ वानरौ स्तः। अहम् अध्यापिका अस्मि। एते अध्यापकाः सन्ति आवां धनिकौ स्तः। अहं वृद्धः अस्मि। एताः बालिकाः सन्ति युवां श्रमिकौ स्तः। त्वं धनिकः असि। हाँ, वयं युवां श्रमिकौ। श्रमिकौ स्तः स्तः न स्तः, थकार है। स्तः। हाँ,
स्थः। अस्तु महोदय। त्वं धनिकः असि, वयं श्रमिकाः स्म, ते पुष्पे स्तः। अहं निर्धनः अस्मि, यूयं सज्जनाः स्त, ते अध्यापिके स्तः। अहं छात्रः अस्मि, ते आरक्षकाः सन्ति, एते लेखन्यौ स्तः। अहं भक्तः अस्मि, ताः गृहिण्यः सन्ति, ते यन्त्री स्तः। त्वम् ईश्वरः असि, एताः सेविकाः सन्ति, युवां चतुरौ स्तः। सः गणेशः अस्ति, यूयं कर्मकराः स्त, आवां राष्ट्रभक्तौ स्वः। सा लता अस्ति, ते निर्धनाः सन्ति, एते बालिके स्तः। अहं मोहनः अस्मि, वयं शूराः स्मः, आवां गृहिण्यौ स्वः। त्वं रमेशः असि, वयं देशभक्ताः स्मः, युवां सेविके स्तः। उत्तमं, सम्यक् सम्यक् उत्तमम्